अथ श्रीपुरुषोत्तमक्षेत्रमहात्म्यं स्कन्दपुराणान्तर्गतं द्वादश अध्यायः उद्यत्कूटितिपाकरापमनिशं शङ्खं कथां पङ्कजं चक्रं बिभ्रतमिन्दिरावसुमती संशोभितपार्श्वोद्वयं कूटीरङ्गतहारकुण्डलधरं पीताम्बरं कौस्तुभदीप्तं विश्वधरं सवक्षसि लसत् श्रीवत्सचिह्नं भजे लसत्श्रीवत्सचिह्नं भजे। जैमिनी मुनि द्विजगणस्य उद्देश्यं कथयति यत् हे ब्रह्मनन्दनः, नारदस्य वाक्यं श्रुता श्रुत्वा राजा इन्द्रतिम्न यः परिश्रमः कृतः स निश्चितरूपेण सफलः भविष्यति इति आनन्दमनसा स राजा विचारितवान्। भूजन्मपुण्यफलहितः कार्ये सहायतया सः राजा इन्द्रतिम्नः कृतार्थः इति सर्वेभ्यः विज्ञापितवान्। इत्थं चिन्तयित्वा राजा नारदमहर्षे हस्ते धृत्वा तम् अन्तःपुरं नीतवान्। इन्द्रदिम्न महर्षिनारदं यथाविधि सम्मानप्रदर्शनपूर्वकं तस्य सत्कारं च कृतवान्। निशान्ते प्रभाते जाते स्वस्य नित्यकर्म समाप्य राजा माधवं पूजयन् महानदीं तीर्त्वा नृपतिप्रदर्शित मार्गे गमनम् अकरत्। इन्द्रदिम्न सैन्यैः सह एकाम्रकाननं गत्वा उपस्थितसञ्जातः। गन्धवः शीततया वेगवतीः नदीः तीर्त्वा यदा अग्रेसरन् तदा दूरात् शङ्खं चाचरी काहली मृदङ्गमूरजः इत्यादि वाद्यध्वनिं श्रोतुम् अपारयत्। महाराज इन्द्रदिम्नः कटिलिङ्गेश्वर लिङ्गराजस्य पूर्वाह्निकपूजा सञ्जात इति अस्मात् वाद्यध्वनि कारणात् ज्ञातुम् अपारयत्। यस्मिन् स्थाने नीलमाधव विराजते तत्स्थानं भगवान् गुप्तभावेन कथं संरक्षति कोऽपि तत्स्थानं ज्ञातुं न पारयति। अनतिदूरे शरणागतं शरणदानं कारयन् घोरीपती श्रीसदाशिव एकाम्बरक्षेत्रे अवस्थानं करोति स्म। अवन्तिपति इन्द्रदिम्नः बहुपूर्वं दुर्दन्तत्रिपुरासुरं कथं सदाशिव शराघातेन तस्य निपातनमकरात् तत्तु चिन्तितवान्। परमपवित्रः पार्वतीपति सदाशिव जगिराज सर्वेभ्यः आशु वरप्रदानकारी श्री सदाशिव तत्रैव विराजते। महर्षि नारद अकथयत् नीलकण्ठ ब्रह्मचारिवेषेण हिमगिरिशिखरे तपस्याम् अकरत्। तत्रैव पार्वत्या मतानुसारं श्रेष्ठतीर्थप्रयागं परित्यज्य पूर्वसागर गङ्गायाः उत्तरतटे पञ्चकशपरिमिता शतशत अट्टालिका परिवृता असङ्ख्य उपवनानि रमणीयपुरं बहुविधतीर्थैः मानवगणैः च परिपूर्णं वाराणसीनगरीं विश्वकर्मणा कथं निर्मितवान् तत्तु अस्माभिः चिन्तनीयं। विश्वकर्मा इमां पुरीं सुप्रवर्णं च कारितवान्।
पवित्रगङ्गाजलिनधूतं च अकारयत्। पशुपतिसदाशिव गिरिराजतनया पार्वती स्वर्णमया प्राचीरवेष्टितचतुर्दिक्षुरत्नस्तम्भपरिपूर्ण सुशोभित अट्टालिका युक्तरत्नमय पुर्यां विहरन् अग्रेसरति स्म। भवभयविनाशकारी मोक्षप्रदानकारी तत्वाराणसीपुरं विश्वनाथः कदापि न परित्यागं करिष्यति इति विचिन्त्य उमामहेश्वराभ्यां पितरं मातरं च न स्मृत्वा बहुकालपर्यन्तं तत्र वनवासः कृत। वाराणस्यां शिवकटिलिङ्गं संस्थाप्य बहुदिनात् परं कैलासपर्वतं पुनः प्रत्यावर्तनं कृतम्। बहुराजभिशासितं वाराणसीं पुरीं द्वापरयुगे काशीनाम राजा शासनं करोति स्म। तस्य उग्रतपश्चरणेन सः काशीराज आत्मानं त्यजीयान् मन्यमानः श्रीकृष्णं युद्धार्थम् एकदा आमन्त्रितवान्। शङ्खचक्रधारी अन्तर्यामी श्रीकृष्णः इमां कथां विज्ञाय सहस्रसूर्य तेजसम त्यजीयान् अति उग्रह तेजसम्पन्न सुदर्शनचक्रं काशीराजं विनाशयितुं प्रेरितवान्। यदा काशीराजस्य सुन्दरप्रासादः सुदर्शनचक्रेण भस्मीभूतसञ्जात। इमां कथां श्रुत्वा पिनाकधन्वा शिशिवेन युद्धक्षेत्रम् अपि निर्गतम्। पाशुपतास्त्रेण सह प्रमथगणः सुदर्शनस्य तेजसा भस्मीभूतः सञ्जायते स्म। श्री सदाशिवः भयभीतः सन् अस्मिन् समये श्रीमन्नारायणं श्रीपुरुषोत्तमं श्रीजगन्नाथं स्तुतिं कर्तुं प्रारब्धवान्। हि श्रीमन्नारायण, भवान् परमात्मा, परात्परः, नित्यज्ञानमयः, परम आश्रय सचिदानन्दस्वरूप नित्यनिरञ्जनः एव। हि जगत्स्वरूप, हि जगत्कारणः, हि जगन्नाथः, सत्त्वरजतमगुणानां प्रकाशकारी सृष्टितिथिविलयकर्तारूपेण सुप्रसिद्ध हे मायाच्छन्नः भवान्। स्वयं प्रकाशितं भवन्तम् अहं वारं वारं नतशिरसा प्रणमामि। यस्य कटाक्षपातेन कटिशप परार्थ ब्रह्मा शिवः शर्चनं कुर्वन्ति। विश्वात्मा विश्वरूपेण यस्य अवस्थानं तं यस्य अवस्थानम् एव तं एव वारं वारम् अहं प्रणमामि। त्रिपुरदहनकारी चक्ररूपं परित्यज्य प्रसन्नवदन शङ्खचक्रधारी गरुडोपरि अवस्थाय वनमालविभूषितहारकुण्डलकेयूरमुकुटप्रभृतिपरिशोभित वामकलिलक्ष्मीदेवी दक्षिणपार्श्वसत्यभामां धारयन् नीलमेघसमानकान्तिसुशोभित करुणासागर श्रीहरि क्रोधेन भयभीतं महादेवम् अकोथयत्। हे शम्भ, तव इयं दुर्बुद्धिः किमर्थं सामान्यकीटशत्रुसहस्य काशीराजनिमित्तं त्वं किमर्थं युद्धम् एव करति? हे शम्भ, अस्माकं प्रभाव त्वं किं न जानासि? तव पाशुपतास्त्रं जगत् क्रेतुं समर्थ यदा अस्ति तर्हि किमर्थम् एतादृशं क्रोधं प्रदर्शयति भवान्? यदि पार्वत्या सह चिरकालं वाराणसीपुरे निवसितुमिच्छति तर्हि दक्षिणमहोदधिकुले अवस्थितसुशोभितनीलाचलपर्वतजत्विरजामण्डलात् आरभ्य दशयोजनदूरे अवस्थित एव चित्रत्पलानदीकूलात् दक्षिणसमुद्रपर्यन्तं प्रतिपदं पुण्यस्थानेन परिशोभिततिपवित्र नीलगिरिमक्षथाम्नि अवस्थानं कुरु। नीलकान्तमणिमयचतुर्थमूर्तिं धृत्वा तत्रैव
अवस्थानं कुरु हि त्रिपुरान्तक पार्वत्या सह तत्र गत्वा निर्भयं निवासं कुरु। येन अस्मा तत्र गत्वा त्वां कटिलिङ्गस्य अधीश्वरलिङ्गराज भावेन अभिषिक्तम् अभिषिक्तः भविष्यति। सर्वतीर्थमय काशीधाम स्थित मणिकर्णिका तीर्थे तिष्ठन् सर्पं गर्पं परिहर शीघ्रम् एकाम्रकाननं गमनं कुरु। नारद कथयत् यत् श्रीवासुदेवस्य इमां कथां शिवकृताञ्जलिपूर्वकं नतशिरसा स्वीकृत्य श्रीवासुदेवस्य मधुरवचनेन तम् अकथयत्। हे जगन्नाथ, हे जगन्निवासः, आश्रितनरस्य त्रिताप दूरीकरणार्थं भवानेव समर्थ अस्ति। हे जगत्पति, तव आज्ञापालनेन मम कल्याणं भवति। हे प्रभ, मूर्खता हेतमत्वा राज अहंकार प्रकटित तत्तु भवता अनुग्रहेण क्षन्तव्यम् एव स क्षन्तव्य एव स अहंकार। हे देवेश, भवान् यत् आदेशं प्रयच्छति अहं तत् शिरोधार्यं कृत्वा मङ्गलप्रदमुक्तिप्रदपुरुषक्षेत्रं नूनम् एव गमिष्यामि। अत्रैव कश्चित् शङ्का नास्ति। जैमिनी पुनः अकथयत्। नरदात् इमां कथां श्रुत्वा प्रफुल्लमनसा राजा इन्द्रतिम्न विस्मयहर्षत्फुल्ललोचनाभ्यां नारदम् अकथयत्। हे ब्रह्मन्, भवान् अत्युत्तमां कथां श्रापयति। यत्र उमापतिमहाशिवपुरुषोत्तमविष्णु द्वयम् अवस्थानं कुरुतः स्म तत् परमं पवित्रं स्थानम् इव वर्तते। बिन्दुनामकतीर्थे सरोवरे स्नात्वा तीर्थतटस्थ श्रीवासुदेवं यथा विधि पूजार्चनाम् अकरत्। अत्र बलदेवेन सह लक्ष्मीनारायणं च समर्च्य सन्तोषलाभम् अकरत्। पितामह ब्रह्मा साक्षात् उमाकान्तम् अत्र स्थापनम् अकरत्। अतः वयं न तत्र गत्वा भगवतः शिवस्य सदाशिवस्य दर्शनं करिष्याम इति अत्र नास्ति कश्चित् काचित् द्विधा। हे द्विजगण, परमेश्वर भगवान् सदाशिवराज्ञ उपरि सन्तुष्टः सन् अकथयत्। हे राजन्, तव इव विष्णुभक्त वैष्णवः पृथिव्यां विरलः। अतीव तव पूर्वं सङ्कल्पित अभीष्टनिश्चय नूनम् एव अभीष्टनिश्चयं नूनम् एव पूर्णं भविष्यति। एतत् क्षेत्रं विष्णः कलैवरस्वरूप तन्मध्ये अन्तर्वेदी विष्णः हृदयस्वरूपम्। अहं तत्र ताम् अन्तर्वेदीं संरक्षितुं विष्णुद्वारा अष्टभागेन विभक्त अस्मि। शङ्खसमानम् अस्या विद्या अग्रभागे अहं दुर्गया सह नीलकण्ठनाम्नः विख्यात सन् अवस्थानं करोमि। श्रीहरिनीलमाधव तस्मात् स्थानात् अन्तर्हित अस्मिन् समये सञ्जातः। मम आज्ञया तत्र नृसिंहदेवं प्रतिष्ठां कृत्वा सहस्रम् अश्वमेधयज्ञस्य अनुष्ठानेन प्रभुं तत्र सन्तोषम् अकारयत्। यज्ञशेषे एकस्य अद्भुतवृक्षस्य दर्शनं च प्राप्तवान् नारदं श्रीलिङ्गराज सदाशिव अकथय। हे मुनिश्रेष्ठः, ब्रह्मरूप अयं वृक्ष विश्वकर्मा चतुर्थमूर्तिं निर्माणं करिष्यति। मूर्तीनां प्रतिष्ठापनार्थं स्वयं ब्रह्म अपि ब्रह्मलोकात् अत्र आगमिष्यति। निष्पापराजा तत्र सहस्रवर्षपर्यन्तम् अवस्थाय सहस्रसङ्ख्यक अश्वमेधयज्ञम् अनुष्ठाय श्रीविष्णुः श्रीमज्जगन्नाथस्य सन्तोषं कर्तुं प्रयासम् अकरत्। दारुनिर्मित विग्रहं दर्शनं च अकरत्। हे महर्षि नारद, विविधेषु मोक्षपथेषु पुरुषोत्तमक्षेत्रैः निवासः साधुच्यमुक्तिम् आनयति। अतः साधुच्यमुक्तिलाभार्थम्
अयम् इदं पुरुषोत्तमक्षेत्रं सर्वेषां कृते सहायकं भवति। हे देव देव महादेव सैन्यैः सह पुरुषोत्तमक्षेत्रं प्रवेशं कुरु। राजा इन्द्रदिम्न नीलकन्दरे अवस्थाप्य अश्वमेधरूपमहायज्ञकर्मणि तत्र निरतः अस्ति। भगवान् सदाशिव नारदस्य प्रार्थनां स्वीकृत्य अनुमतिप्रदानेन सह तस्मात् स्थानात् अन्तरहितम् अभवत्। वन्दे श्रीपुरुषोत्तमम्।